आत्मीय मित्राणि अस्माकं गृहं संस्कृत गृहं करणीयं कथं कर्तुं शक्यते यदि गृहे एकः संस्कृत अभ्यासस्य प्रारंभं करोति सः गृहे संस्कृत वाक्यानि वक्तुं आरंभं करोति तदा गृहे अन्येषां अपि संस्कृत अभ्यासः भवति पुनः गृहे सर्वेषां वस्तूनां उपरि संस्कृत नाम लिखित्वा स्थापयतु संस्कृत व्यवहार वाक्यानि दैनंदिन उपयोगीनि संस्कृत वाक्यानि लिखित्वा स्थापयतु गृहे एक समय निश्चयं करोतु तस्मिन् समये सर्वे संस्कृतेन वदेयुः इति सामूहिक रूपेण दैनंदिन व्यवहारस्य उपयोगिनां वाक्यानां अभ्यासं कुर्वन्तु तथा एवं बहवः उपायाः सन्ति संभाषण संदेश पत्रिकायां एकः लेखः प्रकाशितः संस्कृत गृहं इति तत् लेखनम् अपि भवन्तः पठन्तु एवं सर्वेषां उपायानां प्रयोगं कृत्वा स्वगृहं संस्कृत गृहं करणीयं यदि गृहे संस्कृत व्यवहारः भवति तर्हि भाषाभ्यासः सरलतया भवति अपि च गृहे सर्वेषां संस्कृत शिक्षणं भवति गृह समीपे अन्य गृहेषु बन्धूनां मध्ये संस्कृत प्रचारः भवति गृहे संस्कृत भाषा मातृभाषा रूपेण स्थायी रूपेण तिष्ठति बालानां अपि संस्कृत शिक्षणं भवति पुनः संस्कृत मातृभाषी परंपरा उज्जीविता भवति।